अष्टावक्रं उवाच अविनाशिनमात्मानम् एकं विज्ञाय तत्त्वतः तवात्मज्ञस्य धीरस्य कथमर्थार्जने रतिः। आत्मा ज्ञानादहो प्रीतिः विषयभ्रमगोचरे सुप्तेरज्ञानतो लोभो यथा रजतविभ्रमे। विश्वं स्फुरति यत्रेदं तरङ्गा इव सागरे शोकमस्मीति विज्ञाय किं दीन इव धावसि। श्रुत्वापि शुद्धचैतन्यम् आत्मानमतिसुन्दरम् उपस्थेत्यन्तसंशक्तो मालिन्यमधिगच्छति। सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि मुनेर्जानत आश्चर्यं ममत्वमनुवर्तते। आस्थितः परमाद्वैतं मोक्षार्थेऽपि व्यवस्थितः आश्चर्यं कामवशगो विकलकेलिशिक्षया उद्भूतं ज्ञानदुर्मित्रम् अवधार्याति दुर्बलः। आश्चर्यं काममाकाङ्क्षे कालमन्तमनुश्रितः इहामुत्रविरक्तस्य नित्यानित्यविवेकिनः। आश्चर्यं मोक्षकामस्य मोक्षादेव विभीषिका। धीरस्तु भोज्यमानोऽपि पीड्यमानोऽपि सर्वदा आत्मानं केवलं पश्यन् न तुष्यति न कुप्यति। चेष्टमानं शरीरं स्वं पश्यत्यन्यशरीरवत् संस्तवे चापि निन्दायां कथं क्षुभ्येत्महाशयः। मायामात्रमिदं विश्वं पश्यन् विगतकौतुकः अपि सन्निहिते मृत्युौ कथं त्रस्यति धीरधीः। निःस्पृहं मानसं यस्य नैराश्येऽपि महात्मनः तस्यात्मज्ञानतृप्तस्य तुलना केन जायते। स्वभावादेव जानानो दृश्यमेतन्न किञ्चन इदं ग्राह्यमिदं त्याज्यं सखिं पश्यति धीरधीः। अन्तस्त्यक्तकषायस्य निर्द्वन्द्वस्य निराशिषः यदृच्छया गतो भोगो न दुःखाय न तुष्टये।